कषन्तौ दोन्मूले कनककलशाभौ कलयता नवद्रातुं भङ्गान् अलमिवलग्नं तनुभुवा त्रिदानद्यं देवी त्रिवलिलवली वल्लिभिरवा गुरुत्वं विस्तारं क्षितिधरपति पार्वती निजात् नितम्बादाचिद्या परिहरणरूपेण विदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमती नितम्बा प्राग्वारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदली काण्डपटली उभाभ्यामोरुभ्याम् उभयमपि निर्जित्य भवति सुहृताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विदग्ने दानोभ्याम् विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते विशङ्गौ जङ्घेते विषमविशिखो बाणमकृता